कृतम्। आम्। संगः सत्सु विधीयतां भगवतो भक्तिर्दृढ़ा धीयताम् शान्त्यादिः परिचीयतां दृढ़तरं कर्माशु संत्यज्यताम् सद्विद्वानुपसृप्यतां प्रतिदिनं तत्पादुका सेव्यताम् ब्रह्मैकाक्षरमर्थ्यतां श्रुतिशिरो वाक्यं समाकर्ण्यताम्। गतपर्याये अस्माभिः भगवतः भक्तिः दृढ़ा आधीयताम् एतस्मिन् विषये पर्याप्तमात्रायां बहुदीर्घं न परन्तु पर्याप्तमात्रायां चर्चा द्वारा विषयः अवगतः। इदानीमस्ति शान्त्यादिः परिचीयताम्। शान्त्यादिः अर्थात् शमः दमः इति गुणविशेषौ स्तः। इन्द्रियनिग्रहः, बाह्येन्द्रियनिग्रहः, अंतरिन्द्रियनिग्रहः। पुनः बाह्येन्द्रियनिग्रहेण सह अंतरिन्द्रियनिग्रहेण सह अन्ये अपि केचन अंशाः अर्थात् अन्याः सम्पत्तयः अपि आगच्छन्ति। यद् षट् सम्पत्तयः सन्ति शम दम तितिक्षा उपरति श्रद्धा समाधानम् इत्यादयः। कदाचित् अग्रे समयं प्राप्य तस्मिन् विषये अपि चर्चयिष्यामः। एवं तेषामपि समावेशः इति चिन्तनीयं। परन्तु विशिष्य किमस्ति, यदि ईश्वरचिन्तनं करणीयमस्ति, भक्तिः भजनं करणीयमस्ति, अस्माकं शास्त्राणां तादृशग्रन्थानाम् अध्ययनं करणीयमस्ति, तर्हि मनसः एकाग्रता बहु आवश्यकी भवति। यदि मनसः एकाग्रता नास्ति तर्हि कदाचित् अस्माकं दृष्टिः चक्षुः तत्र मन्त्रेषु श्लोकेषु अथवा विवरणेषु भविष्यति, परं मनसि ते सर्वे अंशाः अंकिताः न भविष्यन्ति। यदि मनः तान् सर्वान् अंशान् स्कैन न करोति प्रॉपर्ली, तर्हि चित्ते न तिष्ठन्ति ते विषयाः। चित्ते यदि तिष्ठन्ति तर्हि वारं वारं स्फुरणं भवति, स्मृतिः भवति, अन्यथा स्मृतिः अपि न आयाति। एतदर्थं अत्र शान्तिः अत्यन्ता आवश्यकी भवति, यतः मनः शान्तं भवतु। अतः तदर्थं मनसः शान्त्यर्थं वस्तुद्वयम् अति अनिवार्यं भवति। प्रथमं वस्तु अस्ति इन्द्रियनिग्रहेषु बाह्येन्द्रियनिग्रहः। द्वितीयः विषयः अंशः अस्ति अंतरिन्द्रियनिग्रहः, अर्थात् एकं तु शमः, द्वितीयं दमः। तो शमः अंतरिन्द्रियनिग्रहः, दमः बाह्येन्द्रियनिग्रहः। यतः वयम् इदानीमपि अहं वदन् अस्मि, भवन्तः इदानीं शृण्वन्तः सन्ति, परन्तु कुतश्चित् कश्चन शब्दः भवति चेत् अनुक्षणम् अस्माकं श्रोत्रपर्यन्तम् आगच्छति, श्रोत्रेन्द्रियम् आकृष्टं भवति। पुनः तस्मात् कारणात् श्रोत्रं श्रोतुं शक्नोति परं द्रष्टुं न शक्नोति। अतः वयं द्रष्टुम् तत्र प्रयासं कुर्मः, अतः चक्षुरिन्द्रियं तत्र नयामः, अतः नेत्रे तत्र गच्छतः कुतः ध्वनिः इति। एवं इन्द्रियाणाम् एतत् किं वदामः स्वभावः अस्ति। यत्किमपि विश्वे जायमानम् अस्ति
यत् घटितं भवति तत् मया ज्ञातव्यम्, अतः तदर्थं सर्वाणि इन्द्रियाणि प्रयत्नरतानि भवन्ति। एवं चेत् पुनः मनः अपि, यदि अंतरिन्द्रियं मनः अपि तस्मिन् कार्ये अस्ति, तर्हि तेन सह अर्थात् तैः इन्द्रियैः सह मनः अपि धावनं करोति। तदर्थम् उभयत्र अस्माकं कृते कौन्सलिङ्ग् आवश्यकं भवति। एकं तु मनसः अपि बोधनं, संबोधनम्, अर्थात् अंतरिन्द्रियस्य, पुनः बाह्येन्द्रियाणां कृते अपि संबोधनम् आवश्यकम्। यथा हे श्रोत्रेन्द्रिये, इदानीं बहिः जगति यत्किमपि प्रचलति तत्सर्वं त्यक्त्वा अति महत्वपूर्णः विषयः अस्ति, अत्रैव तिष्ठताम्। तथैव चक्षुरिन्द्रियस्य कृते अपि एवं यदा वयं कौन्सलिङ्ग् कुर्मः, शृणुमः किम् इच्छति, पुनः बोधयामः किं करणीयं, तदा अस्माकं मनः तत्र तिष्ठति। इदानीम् आचार्यः अत्र एतस्मिन् विषये बहु अनिवार्यम् इति विचिन्त्य वदन् अस्ति यत् शान्त्यादिः परिचीयताम्, अर्थात् शान्त्यादि ये विषयाः सन्ति तेषां परिचयनं करणीयं, संग्रहः करणीयः इति। परिचयनम् इत्युक्ते, परि इत्युक्ते समन्तात्, चयनम् इत्युक्ते सिलेक्शन अथवा संग्रह। समन्तात् सर्वदिक्षु, यथा वयं पुष्पाणां चयनं कुर्मः, पुष्पाणि स्थापयामः, तद्वत् एतेषामपि चयनं करणीयमस्ति। एतेषाम् इत्युक्ते एतस्य विशेषतः शान्त्यादि अर्थात् समः दमः इत्यनयोः आवश्यकतानुसारम् अन्येषामपि गुणानाम्, अतः शान्त्यादि इति विशेषगुणाः सन्ति। प्रथमे श्लोके विवेक वैराग्यादीनां चर्चा कृता अस्ति, अर्थात विवेकः वैराग्यम् इत्यादि सर्वं यथा भवेत्। पश्चात् सत्संगेन भगवद्भक्त्या तस्मिन् दृढतां प्राप्तुं सूचितं भगवता। सत्संगद्वारा अस्माभिः विवेकः वैराग्यम् एतद् यत् प्राप्तम् अस्ति, वारं वारं यदा वयं सत्संगं कुर्मः, ईश्वर विषये आत्मनः विषये यदा वयं श्रवणं कुर्मः, तर्हि वैराग्यम् इत्यादिकम् एतद्यदस्ति तद् दृढं भवति। अतः तद् विषये दृढतां प्राप्तुं सत्संगस्य आवश्यकता अनिवार्यता इति सूचिता उपरि। इदानीं शमादि आन्तरिक संपत्तिः अस्ति, सा संपत्तिः सूच्यते। तत्र शमादि इंद्रिय निग्रह रूप आंतरिक गुणाः सन्ति। शमादयः इंद्रिय निग्रह रूप आंतरिक गुणाः। गुणाः यथा बाह्य गुणाः भवन्ति, उदाहरणं यथा एकं प्रत्यक्षम् उदाहरणं चिन्तयामः। यथा कश्चन व्यक्तिः अस्ति, स्त्री वा पुरुषो वा, बाह्य सौंदर्यम् अति उत्तमम् अस्ति, अलौकिकम् अस्ति, सुन्दरम् अस्ति, परन्तु आचरणं तस्य सुन्दरं नास्ति। कारणं किमस्ति? आन्तरिक सौन्दर्यस्य अभावः अस्ति। अंतःकरणं पवित्रं नास्ति, अंतःकरणं शान्तं नास्ति, मनः शान्तं नास्ति, मनसि सद्गुण विकासः नास्ति। बहिः सर्वविधम् आकर्षणमस्ति, परन्तु अन्तः आकर्षणार्थं सद्गुणानाम् आवश्यकता भवति। यदि मनस्सु बुद्धिषु इन्द्रियेषु तादृशगुणानां संवर्धनं नास्ति, तर्हि अन्तः अपि तस्य संवर्धनं न भवति। इत्यस्मात् कारणात् अंतरिन्द्रियाणि मनः इत्यादीनि
तदनुसारं तद्योग्यं व्यवहारं न कुर्वन्ति। अतः तद्योग्यं व्यवहारं कर्तुम् आन्तरिकगुणानाम् आवश्यकता भवति। अत्र तु सर्वे व्यवहाराः त्यक्तव्याः सन्ति, केवलम् आत्मचिन्तनं करणीयमस्ति। यावत् कालम् एकवारम् आत्मस्वरूपस्य ज्ञानं न भवति तावत् कालम् अस्माकं मनः इतस्ततः भ्रमणं न कुर्यात्, तथा सावधानी आवश्यकी अस्ति। तदर्थं प्रयासः करणीयः अस्ति। अतः मनसः विक्षेपदूरीकरणाय केचन उपायाः चिन्तनीयाः भवन्ति। तद विचारेण किं भवति? विवेकेन मनसः विक्षेपशान्तिः अस्ति, अर्थात् विक्षेपाः आगच्छन्ति। यदा वयं किञ्चित् विचारं कुर्मः तदा विक्षेपाः आगच्छन्ति। यस्मिन् विषये मनः विक्षिप्तं भवति तस्य स्वरूपं यदि अवगच्छामः तर्हि समस्या समाप्ता भवति। उदाहरणं यथा चिन्तयतु, सामान्य जीवने अस्ति कोऽपि एकः मनुष्यः, सः सर्वदा किमपि किमपि वदन् भवति। प्रातः काले एव एकवारं किमपि एकं वाक्यम् उक्तवान्। तस्य वाक्यं श्रुत्वा मनसि उद्वेगः उत्पन्नः, प्रातः एव मनसः शान्तिः गता। अनन्तरं तद्विषये सः तु वाक्यम् उक्त्वा गतः। इदानीम् अस्माकं मनसि तद्विषये भूचालः अस्ति, सदा सर्वदा तदेव चिन्तनं तस्मिन् विषये एव। अतः तदानीं किं करणीयं? तदा शान्ततया सः यः एतद् वाक्यम् उक्तवान् तस्मिन् विषये किञ्चित् विचारः करणीयः। तस्य स्वभावः कीदृशः? प्रायः एतादृशानि वाक्यानि सः वदन् भवति। यः कोऽपि अस्ति तस्य तर्जनस्वभावः, सः पुरतः विद्यमानस्य किं भविष्यति न विचारयति, केवलं स्वस्य एव विचारं करोति। एवं तस्य स्वभावं यदा चिन्तयामः तदा प्रातः यः कोऽपि आगच्छति सर्वः अपि एवमेव शृणोति। अतः तस्य एवं स्वभावः इति चिन्तयित्वा वयं किञ्चित् तिष्ठामः, तदानीम् अस्माकं मनसः शान्तिः भवति। ओ, तद्विषये वृथा चिन्तनस्य आवश्यकता नास्ति, तस्य स्वभावः तथैव करोति। अतः यथा तस्य स्वभावः, उदाहरणं यथा वृश्चिकः अस्ति, दंशनस्वभावः अस्ति, दशति एव किमपि करोतु। तद्वत् श्वानः अस्ति, शुनकः अस्ति, भुक्कति स्वभावः अस्ति। अतः यादृशः स्वभावः भवति तादृशः व्यवहारः तस्य भवत्येव। एवं चिन्तयामः चेत् समस्याः स्वयमेव गच्छन्ति। एवं तथापि अत्र तु एकम् उदाहरणम् उक्तवान्। अत्र इतोपि किञ्चित् विस्तृततया चिन्तयामश्चेत् तादृशाः के घटकाः सन्ति, के अंशाः सन्ति, यस्मिन् विषये चिन्तनं करणीयम्। अतः उपायद्वयं वयं चिन्तयामः। अत्र किमस्ति? मनसः शान्ति विषये वयम् इदानीं चिन्तयन्तः स्मः। अस्माकं मुख्य अंशः, मेन् पायिण्ट् अस्ति। प्रथमः उपायः अस्ति दोषदर्शनं। दोषदर्शनम् इत्युक्ते जनानां दोषदर्शनं न, जनानां कृते तु सदा सर्वदा गुणदर्शनं। कश्चन व्यक्तिः अस्ति, सः व्यक्तिः अयोग्यः इति चिन्तयामः, तस्मात् कारणात् मनसि विक्षेपः भवन्ति। परन्तु तस्मिन् केचन गुणाः अपि स्युः। यदि गुणदर्शनं कुर्मः तर्हि सः व्यक्तिः अस्माकं मनसि वृथा विक्षेपम् उत्पादयति स्म। तो विक्षेप उत्पादनस्य कारणं सः जनः न भविष्यति। तत्र तस्मिन् पक्षे विचारः करणीयः व्यक्तीनां विषये। परं परिस्थितिः, पदार्थाः, वस्तुनः सन्ति, वस्तूनि सन्ति, ते अपि विक्षेपम् उत्पादयन्ति। तद्विषये कथं चिन्तनीयम्? अतः तत्र दोषदर्शनं यदि कुर्मः, यथा वस्तुषु वयं सौन्दर्यदर्शनं कुर्मः, तद्वत् तस्मिन् दोषदर्शनं यदा कुर्मः
तदा अस्माकं समस्यानां निराकरणं भवति। अच्छा, के दोषाः भवितुमर्हन्ति? एकं तु वस्तु यदस्ति कष्टसाध्यत्वमस्ति, अर्थात पदार्थस्य प्राप्तिः, विषयस्य प्राप्तिः, भोगविषयस्य प्राप्तिः, सुखविषयस्य प्राप्तिः, एतत् सर्वमपि कष्टसाध्यमस्ति। कष्टसाध्यम् इत्युक्ते वयम् आदिनं प्रयासं कुर्मः, सर्वे गृहस्य जनाः आनन्देन तिष्ठन्तु, सुखिनः भवन्तु। यत्र कार्यं करोमि तत्रापि सर्वे जनाः आनन्देन तिष्ठन्तु, सुखिनः भवन्तु, कस्यापि किमपि कष्टं न भवेत्। वयम् आदिनं प्रयासं कुर्मः, परन्तु परिणामः कः लभ्यते? परिणामः किमर्थं न लभ्यते? तस्य कारणमस्ति, एतस्मिन् जगति केवलम् एकं जनं पूर्णः सन्तुष्टः भवतु इति प्रयासं कुर्मः चेदपि सः जीवने कदापि 100% सन्तुष्टः न भवति। इदानीं 100% सन्तुष्टः न भवति इति दोषदर्शनम्। तदर्थं किं किं कुर्मः? आयासः अस्ति, अर्थात बहु प्रयासं कुर्मः, कदाचित् अस्माकं कार्यमपि त्यजामः। तथैव वस्तूनां विषये अपि भवति। उदाहरणार्थम् एकं वस्तु अस्ति, गृहे किमपि एकं नूतनं किमपि आनीतं XYZ, तत् आनेतुं धनस्य कृते, धनार्जनस्य कृते प्रयासः, शनैः शनैः किञ्चित् किञ्चित् कृत्वा धनरक्षणं, तस्मात् तस्य वस्तुनः आनयनम्, अतः कष्टसाध्यत्वम् अस्ति, एवमेव न प्राप्यते। पुनः तद् यत् वस्तु आनीतमस्ति तद् कति दिनानि तिष्ठति? शनैः शनैः पुरातनं भवति। यथा पुरातनं भवति तथा एकैकाः समस्याः अपि उद्भूताः भवन्ति, नूतनं प्राब्लम् आगच्छति, शाइनिंग गच्छति, तस्य रिजल्ट् अपि न्यूनं भवति। मन्दं मन्दं कृत्वा वस्तुः क्षयं प्राप्नोति, अन्ततो गत्वा समाप्तं भवति। अतः क्षयिष्णुत्वं। तृतीयः अंशः अस्ति पारैष्णुत्वम्, अर्थात तस्य वस्तुनः मर्यादा अस्ति, लिमिटेशन अस्ति। सर्वं तद्वारा साधयितुं न शक्यते, तदर्थम् अन्यद् आवश्यकं भवति। फॉर एग्जांपल एकं मोबाइल आनीतं चेत् पुनः द्वितीयदिने चार्ज करणीयं, चार्जिंग गतं चेदपि कार्याय नास्ति। अतः सर्वविधमर्यादाः तत्र स्थिताः भवन्ति। पारैष्णुत्वम् इति एकं, दुःखरूपत्वं, दुःखरूपता तदपि अस्ति। अर्थात वस्तु नष्टं भवति चेत् महद्दुःखं, केनचित् चोरितं चेत् महद्दुःखं, किञ्चित् कार्यं करोति किञ्चित् न करोति चेदपि महद्दुःखं। नूतनं मोबाइल आनीतम्, अनन्तरं किञ्चित् पतितं, कैमरा भग्नम् अभवत्, तदपि दुःखम्। इदं इदानीं परिवर्तनं कारणीयं। स्क्रीन् गतं चेत् तदपि दुःखं, नूतनमेव आसीत्। अतः पूर्णं समाप्तं चेत् महद्दुःखं, दुःखमस्ति एव, एकस्मिन् दिने समाप्तं भवत्येव। तावदेव न, यावता धनेन सः पदार्थः वस्तु आनीतं, तावता एव धनेन ततोपि उत्तमं वस्तु यदि कोऽपि आनयति तद् दृष्ट्वापि दुःखं भवति। ओ एतावत् धनं दत्त्वा अहं तु व्यर्थम् एतद् आनीतवान्, तद् आनेतव्यमासीत्, इदानीं तु धनमपि व्ययितम्। अतः प्रत्येकमपि पदार्थः यद्यपि कार्याय अस्ति, सुखं ददाति इति प्रतीयते, तथापि तस्मिन् दुःखरूपत्वं तु अस्ति एव। अतः विषयेषु चतुर्विध दोषदर्शनं यदि वयं कुर्मः तर्हि अपि तस्मात् निवृत्तिः भवितुमर्हति। कष्टसाध्यत्वं, क्षयिष्णुत्वं, अनन्तरं पारैष्णुत्वम्, अर्थात् तस्य मर्यादाः, परिच्छिन्नता, दुःखरूपत्वं,
धिगर्थः क्लेशकारणम्। कश्चन वदति अर्थः क्लेशकारणमस्ति, अतः धिक् एवम् इति एकविधमस्ति। द्वितीयविधमस्ति प्रतिपक्षभावना करणीया। किमर्थम् इत्युक्ते एकविधमिति यथा विषयाणाम् अर्जने दुःखं, नाशे दुःखं, व्यये दुःखं, धिगर्थः क्लेशकारणम् इति सुभाषितस्य एकं चरणमस्ति। विषयाणाम् अर्जने दुःखं, विषयाणाम् अर्जनं कुर्मः तत्र दुःखमस्ति, संपादने दुःखमस्ति, नाशे दुःखमस्ति, व्ययः भवति चेदपि दुःखमस्ति। अर्थात धिगर्थः क्लेशकारणम्, अर्थात क्लेशकारणमेव अस्ति, तस्मात् दिक्। अस्तु, द्वितीयः उपायः अस्ति प्रतिपक्षभावना। यथा नाणकस्य अपरः पक्षः इव, यथा नाणकं भवति कॉइन, तस्य एकस्मिन् पक्षे एकं, द्वितीय पक्षे एकं, तद्वत् प्रतिपदार्थं तेषां भवति। కానీ ఇక్కడ ఈగలు ఉంటున్నాయి ఏమిటి నాకు అర్థం కావట్లేదు ఈ చెట్టు మీద ఈగలు ఏమిటి ఈగలు कृपया भवतः माइक कृपया माइक स्वामीजी तत्र आल् म्यूट् कर्तुं शक्नोति स्वामीजी आं करोमि ओके अच्छा म्यूट मध्ये गत्वा ऑल म्यूट करणीयम् या अहं लिखितवान् सः न दृष्टवान् इति मन्ये आम् भवतु अस्तु भवतु पश्यामः इदानीं किञ्चित् विक्षेपः भवति चेत् विषयः गच्छति किल। तो प्रतिपक्ष भावना अर्थात नाणकस्य अपरः पक्षः एव। प्रतिपक्ष भावना यद्यपि सद्गुण विकासार्थम् अपि क्रियते। प्रथमं सद्गुण विकासार्थं कथमिति यथा मया उक्तं, कश्चन जनः अस्ति यस्मिन् 10 दुर्गुणाः स्युः परम् एकः सद्गुणः अपि स्यात्। अतः दुर्गुणानां दर्शनं कुर्मः, तदपेक्षया एकं सद्गुणं यदि पश्यामः तदानीमपि अस्माकं दृष्टिः स्वच्छा भवति। एवमेव विषयानामपि अस्ति। विषयेषु यदि प्रतिपक्षभावनां कुर्मः, इदानीं यः विषयः यः पदार्थः आजीवनम् अस्माकं कृते सुखं कल्पयति इति अस्माकम् एका कल्पना अस्ति। तस्य पदार्थस्य विषये यदि वयं चिन्तयामः तर्हि सुखं कल्पयति तदर्थं मया कियत् साधनीयं भवति, अर्थात बहु समयः तदर्थं मम दातव्यः भवति। एवं किमपि यदि वयं चिन्तयामः, चिन्तयित्वा तदा तस्य द्वितीयपक्षस्य अवलोकनं यदा कुर्मः तद्वारापि अस्माकं ज्ञानं भवति। अन्ततो गत्वा सुखमपि किमस्ति, दुःखमेव अस्ति। एकं द्वितीयं दुःखमपि किमपि पाठयित्वा गच्छति। एकं दुःखं यदा आगच्छति तदा किमपि अस्माकं पाठयति। एतद् दुःखम् आगतं, दुःखम् आगतं, तेन कियत् कष्टम् अभवत्, किमर्थं दुःखम् आगतं, दुःखं नागच्छेत् तदर्थं किं करणीयम्। अतः यथा एका त्रुटिः अग्रे उत्तमं कर्तुं पाठान् पाठयति, तथैव दुःखमपि एकं दुःखम् अग्रे तादृशकर्म न कर्तुं पाठान् पाठयति, तद्विषये चिन्तयति। एवं यदा विषयाणाम् उपरि अस्माकं चिन्तनं भवति तदा मनसि तेषां यः प्रभावः अस्ति सः प्रभावः न्यूनः भवति। तृतीयः उपायः अस्ति, बहु उत्तमः उपायः अस्ति, आत्मनिरीक्षणम्।
आत्मनिरीक्षणं कुर्मः। उदाहरणं यथा चिन्तयामः, कदाचित् क्रोधः उत्पन्नः। क्रोधोत्पत्तेः कारणं किम्? किमर्थं क्रोधः उत्पन्नः? मया किमपि तथा उक्तं स्यात्, अथवा मया किमपि तथा प्रतिक्रिया रिएक्ट कृतं स्यात्, किमपि तथा आचरणम् अस्माकं स्यात्, यस्मात् कारणात् तस्य व्यवहारः तथा अभवत्। तस्मात् कारणात् मम मनसि क्रोधः उत्पन्नः, अथवा मम व्यवहारात् तस्य मनसि क्रोधः उत्पन्नः। एवं चिन्तयामः चेत् इतः परं कथं व्यवहर्तव्यं येन क्रोधः न उद्भवेत्, किं करणीयं, मम का त्रुटिः, अथवा कुत्र मया अवधानं न करणीयम्। एवं यदा वयं चिन्तनं कुर्मः तत् चिन्तनमेव अस्ति आत्मचिन्तनम्, आत्मनिरीक्षणं। तद्विषये आदिनं वयं किं किं कुर्मः तदेकवारं यदि उपविश्य चिन्तनं कुर्मः, अद्य आदिनं किं किं कृतं, यत् कृतं तेषु कर्मणः कः प्रभावः, कतिवारं मनसि विक्षेपः उत्पन्नः, विक्षेपः न भवेत् तदर्थं किं न करणीयं, किं करणीयम् इति स्पष्टता भवति। अतः आत्मनिरीक्षणम्, आत्मनिरीक्षणम् इत्युक्ते आन्तर्निरीक्षणं यदा अस्माभिः क्रियते तेन अस्माकं बहु साहाय्यं भवति एतादृश विषयेषु। शान्तं मनः अर्थात रागद्वेषमुक्तं मनः शास्त्रविचारे प्रवृत्तं भवति। तदानीमेव वयं यत्किमपि शृणुमः, पठामः, तस्य एकैकस्य शब्दस्य सम्यक् अवबोधनं भवति, ज्ञानं भवति, तस्मिन् विषये अस्माकं प्रवृत्तिः भवति। अतः गूढार्थमपि तदानीं वयम् अवगन्तुं शक्नुमः। मनः यदि चञ्चलम् अस्ति तर्हि गूढार्थम् अवगन्तुं न शक्यते। मनसि यदि विक्षेपः अस्ति तदानीमपि वयं किमपि अवगन्तुं न शक्नुमः, यतः मनः तु मुख्यं कारणमस्ति। यदि मनः तस्मिन् विषये तस्मिन् विचारे नास्ति, उदाहरणं यथा बहुवारं बहु लाइटली सामान्यम् उदाहरणं ददामि। कोऽपि एकः आगतः, तेन सह परिचयः भवति, सः स्वस्य नाम वदति, वयं तस्य नाम शृणुमः, श्रुत्वा अनन्तरं द्वितीयस्य परिचयः भवति, तस्य नाम शृणुमः, तदनन्तरं तृतीयस्य परिचयः भवति, तस्य नाम शृणुमः, तावता प्रथमस्य नाम किम् आसीत् इति विस्मरणं भवति। कारणं किं? कारणम् एकमेव अस्ति, अस्माकं मनः तत्र 100% नास्ति। 100% नास्ति इत्युक्ते 100% तु कदाचिदेव कस्यापि मनः भवति। 9% अपि यदि मनः भवति तर्हि महता सिद्धिः भवति। अर्थात् किमपि 0.01 वा किमपि वक्तुं शक्यते, तावदेव मनः तत्र भवति। अतः न तिष्ठति यदि मनः तेन सह अस्ति। अतः यदा विचारं कुर्मः, भगवद्गीतायाः श्रवणं कुर्मः, प्रतिशब्दं यः शब्दः श्रूयते तं शब्दं प्रति यदि अस्माकम् अवधानम् अस्ति तर्हि स्पष्टतया सः विचारः आजीवनं तिष्ठति। एतदर्थम् अस्माकं मनसः का स्थितिः एतस्य उपरि एव अस्ति अस्माकं सर्वोऽपि विचारः। शान्त्यादिः अर्थात् आदिपदेन किमस्ति तर्हि शमः, दमः इत्यादयः ये सम्पत्तयः सन्ति याः, ताः सर्वाः अपि स्वीकरणीयाः, चिन्तनीयमिति। युक्ताहार विहारस्य, युक्तचेष्टस्य कर्मसु, युक्तस्वप्नावबोधस्य योगो भवति दुःखः। अर्थात यदि अस्माकं
मनसः शान्तिः अस्ति, मनसि सम्यक् विचारः अस्ति, तर्हि तदा एव समत्वं प्राप्यते। रागद्वेषविनिर्मुक्तं मनः अस्ति, अतः समत्वं प्राप्नोति। समत्वम् एव योगः अस्ति, अतः समत्वम् एव योगः। सः योगः कदा इति कथं? तदानीम् आहारविहारः अपि योग्यरूपेण भवेत्, अस्माकं चेष्टाः कर्माणि अपि योग्यरूपेण भवन्तु, अस्माकं शयनं सुष्ठुशयनम् अर्थात् स्वप्नरहितं। प्रायः अहं श्रुतवान् अस्मि, जनाः रात्रौ यदा शुभरात्रिति कुर्वन्ति, गुड् नैट् अनन्तरं वदन्ति सम्यक् उत्तमं स्वप्नं पश्यतु इति। उत्तमं स्वप्नं पश्यति चेत् नैट् गुड् नास्ति, बेड् अस्ति, सम्यक् निद्रा नास्ति। स्वप्न विना एव शयनं तदेव सुष्ठु शयनम् अस्ति। यदि स्वप्नः दुःस्वप्नः वा सुस्वप्नः वा निद्रायां विक्षेपः भवत्येव। अस्तु, अत्र तु सर्वविधं यत्र अस्माकं समतुलना अस्ति, समत्वम् अस्ति, तदेव सः एव योगः दुःखं हन्ति। अन्यथा अहं योगं करोमि, प्राणायामं करोमि, तथापि शान्तिः मनसि न दृश्यते, चाञ्चल्यं दूरं न भवति। अतः मनसः शान्त्यर्थं योग प्रवृत्तिः अपि इति एकः उपायः। एवं एतानि सर्वाणि अपि साधनानि 40तमं यत् सोपानम् अस्ति तत् सोपानं प्रति नयन्ति इति अस्माभिः न विस्मरणीयम्। 40तमं सोपानं किमस्ति? परब्रह्मात्मना स्थियताम् इति। अर्थात् अस्माकं स्थितिः आत्मस्थितिः भवेत्। आत्मानं विहाय इदानीम् इन्द्रियेषु स्थितिः अस्ति, अतः धावनमस्ति, अतः न्यूनता अनुभूयते। एतद् नास्ति, तद् नास्ति, तत् प्राप्तव्यम्, एतत् करणीयं, तत् करणीयं। यदा आत्मानं विहाय अन्यत्र तिष्ठामः, तदा एव अन्यस्य विषये विचारः भवति। बहवः प्रातः उत्थाय अन्यस्य विषये एव चिन्तनं कुर्वन्ति। शास्त्रेषु भगवान् शङ्कराचार्यः बहुवारं वदति, यदा अनात्मनि जनः भवति तदा कथं स्थितिः भवति इत्युक्ते, मम पुत्रः भद्रसेनः, भद्रसेनः इति पुत्रः, मम आत्मा भद्रसेनः, मम पुत्रः एव इदानीं मम आत्मा अभवत्, मम आत्मा भद्रसेनः। अतः पुत्रे नष्टे अहं नष्टः, पुत्रे तुष्टे अहं तुष्टः, पुत्रे पुष्टे अहं पुष्टः। पुत्रः यदि पुष्टः अस्ति अहं पुष्टः अस्मि, पुत्रः तुष्टः प्रसन्नः अस्ति अहं प्रसन्नः अस्मि। पुत्रस्य रोदनं मम रोदनं, पुत्रस्य दुःखं मम रोदनं, मम दुःखं। वयं पश्यामः, पुत्रः इति उत्तमप्रयोगः अस्ति। बहूनां तु पतिपत्नी विषये अपि दृश्यते, बहूनाम् अन्यविषये अपि दृश्यते। आदिनं शिरः स्वीकृत्य उपविष्टाः भवन्ति, रोदनमेव कुर्वन्ति। कारणं किमस्ति? अनात्मनि स्थितिः अस्ति। आत्मनि स्थितिः भवति चेत् एताः समस्याः न भवन्ति। अतः परमात्मना स्थियताम् इति अन्तिमः यः उपायः अस्ति, अन्तिमा या साधना अस्ति, तदर्थमेव एते प्रयासाः सन्ति। एवं तदनन्तरम् अन्यः विषयः आगच्छति, दृढतरं कर्म आशु संत्यज्यताम्। अर्थात ये दृढ़ कर्माः सन्ति ते दृढ़ कर्माणि सन्ति, तानि कर्माणि शीघ्रं त्यक्तव्यानि। दृढ़ कर्माणि इत्युक्ते किम्? यानि कर्माणि अस्मान् दृढ़तया बध्नन्ति, अर्थात येषां विषये अस्माकं मनः पृष्ठतः धावनं करोति, तत्र तत्र गच्छति, तानि कर्माणि अस्माकं कृते दृढकर्माणि भवन्ति इति एकं लक्षणं। द्वितीयं लक्षणं दृढकर्मणः किमस्ति?
द्वितीयं लक्षणमस्ति यस्य कर्मणः फलं संसारे एव स्थापयति, अर्थात पुनरपि जननं पुनरपि मरणं पुनरपि जननी जठरे शयनम्, एषा या स्थितिः अस्ति एतां स्थितौ एव यानि कर्माणि स्थापयन्ति तानि दृढतर कर्माणि सन्ति। एकं तु दृढं, द्वितीयं दृढतरम्, इतोपि दृढतमं कर्म अपि भवति। दृढतमं कर्म इत्युक्ते महदज्ञानम्, ईश्वरः नास्ति एव इति चिन्तनं। काचित् एका शक्तिः एव सर्वं सञ्चालयति, परन्तु सा शक्तिः का अस्ति? शक्तिः यस्य भवति सः एव शक्तिमान्। शक्तिमान् अर्थात शक्तिमन्तं विना शक्तिः न संभवति। शक्तिः तादृश पदार्थः नास्ति यत्र स्वतन्त्रतया स्थातुं शक्यते। उदाहरणं यथा सौन्दर्यम् इति वदामः, सुन्दरता। सुन्दरता कुत्र तिष्ठेत्? आकारः आवश्यकः, गुणधर्मः आवश्यकः। गुणधर्मः कुत्र तिष्ठेयुः? आकारः आवश्यकः। अन्यदपि उदाहरणमस्ति, यथा गन्धः, सुगन्धिः। सुगन्धिः कुत्र भवेत्? पुष्पे। पुष्पं त्यजति चेत् वायुं त्यजति चेत् कुत्रापि नास्ति, न शक्यते, स्थितिः नास्ति। अतः एते केचन ये गुणाः सन्ति ते सर्वेपि गुणाः तत्र तेषां कृते आधारः आवश्यकः अस्ति। आधारं विना न शक्यते एव। तथैव शक्तिः अपि आधारः आवश्यकः अस्ति। एतदर्थम् ईश्वरः आधारः अस्ति, अतः ईश्वरः सर्वशक्तिमान्। परन्तु अहमपि शक्तिमान् अस्मि। अहं सर्वशक्तिमान् नास्मि, परन्तु शक्तिमान् अस्मि। अहं वक्तुं शक्नोमि, अतः वक्तुं सामर्थ्यम्। अहं चलितुं शक्नोमि, चलनस्य शक्तिः। यदा चलितुं न शक्यते तदा मम शक्तिः नास्ति, अहं चलितुं न शक्नोमि इति वदामः। विचारं कर्तुं न शक्नुमः, अतः विचारस्य शक्तिः नास्ति। शक्तिः आहत्य एकस्मिन् तिष्ठति, अर्थात आधारे। आधारं विना शक्तिः न संभवति। अतः यदि कोऽपि एवं वदति काचित् शक्तिः अस्ति कार्यं करोति, काचित् शक्तिः कुत्र तिष्ठति? यत्र तिष्ठति सः एव ईश्वरः। परन्तु तद्विषये स्वीकर्तुं तस्य बुद्धिः नास्ति। अतः ते किं वदामः? दृढतर कर्मपालकाः सन्ति। दृढतर न दृढतम, तादृशं चिन्तनं तेषां भवति। ते सामान्यतः अपि तस्य अर्थमपि अवगन्तुं न शक्नुवन्ति। अस्तु, एवं कर्माणि आहत्य यदा वारं वारं संसारे एव कर्षणं कुर्वन्ति तानि कर्माणि दृढतर कर्माणि भवन्ति। अन्यानि कानिचन कर्माणि सन्ति तानि दृढ सन्ति, दृढतर कर्माणि न सन्ति। यतः तरप तमप प्रत्ययः इति अधिकतां सूचयति। दृढ कर्माणि इत्युक्ते किमपि कर्म कुर्मः, सुख प्राप्त्यर्थं कर्म कुर्मः अथवा संपत्ति प्राप्त्यर्थं कर्म कुर्मः, पुत्र पुत्री इत्यादि प्राप्त्यर्थं कर्म कुर्मः, उत्तमं गृहं विशालं गृहं अथवा तादृशं यत्किमपि प्राप्तुं कर्म कुर्मः, उत स्वर्गं प्राप्तुं कर्म कुर्मः, उत ईश्वरं प्राप्तुं कर्म कुर्मः। यत्किमपि प्राप्तुं कर्म तो भविष्यति। इदानीम् एतानि यानि कर्माणि सन्ति तानि कर्माणि यादृश कर्माणि सन्ति तादृश जगतः प्राप्तिः भवति। उदाहरणं यथा कोऽपि केवलम् इन्द्रियादि विषयाणाम् एव प्रवृत्तिः इति करोति, तदा तस्य इन्द्रियतुष्ट्यर्थमेव कर्माणि, पुनः तस्य फलमपि तादृशमेव।
अर्थात तस्य जन्म अपि तादृशस्थाने एव भविष्यति यत्र केवलम् इन्द्रियाणां विषये एव विचारः अस्ति। यथा दैत्याः भवन्ति, दैत्याः किं वदन्ति, एतद् मम अस्ति, यत् सर्वं प्रियं तद् मम अस्ति, सर्वं मम समीपे भवतु, एतद् मम। भगवद्गीतायां भवन्तः पठन्ति, अग्रे पश्यन्ति, यदा आसुरी संपत्ति विषये विचारः भवति तदा आसुरी संपत्ति एतद् मम भवतु, तद् मम भवतु, मां विहाय अन्यः विषयः नास्ति। अतः केवलम् इन्द्रियाणां विषये तेषां जन्म तादृश परिवारे तादृश क्षेत्रे भविष्यति यत्र केवलम् एतदेव। वयम् इदानीं पश्यामः, कानिचन बहूनि गृहाणि तथा भवन्ति यस्मिन् गृहे प्रातः कालतः आरभ्य सायङ्कालपर्यन्तं कथं सम्पादनं करणीयम्, अतः शिशुः अपि तदेव शृणोति। यः इतोपि विद्यालयं गन्तुं न आरब्धवान्, पठनं तस्य अवशिष्टं, परन्तु सः पर्यङ्के स्थित्वा अथवा दोलायां स्थित्वा मुखे किमपि क्षीरम् एकं बोटल् स्थापयित्वा अपि तदेव शृणोति, कथम् अनार्जनं करणीयमस्ति, कथं करणीयमस्ति, समयं न नाशयतु, एतद् तदेव चिन्तनं भवति, तदेव शृण्वन् भवति। कारणं सः शिशुः तथा एव पूर्वजन्मनि सम्पादितवान्, तादृशगृहे जन्म प्राप्तवान्। तस्मिन् गृहे भगवच्चर्चा नास्ति, स्वाध्यायः नास्ति, सत्सङ्गं नास्ति, प्राणायामः नास्ति, योगः नास्ति, तदेव अस्ति। प्रातः कालतः उत्थाय दन्तधावनमपि न कृतं, भोजनम् आरब्धं, भुक्त्वा धावनं, स्नानमपि न कृतं, धावनं कृतं, तादृशमेव जीवनं भवति। अतः सर्वेषामपि कारणानि भवन्ति एतानि कर्माणि। कानिचन कर्माणि तथा सन्ति, यानि कर्माणि अस्मान् तादृश वातावरणे स्थापयन्ति। वयं पश्यामः, केचन बालाः भवन्ति, तादृश आध्यात्मिक गृहे जन्म भवति, यस्मिन् गृहे आध्यात्मिक चिन्तनम् अस्ति, ज्ञानचर्चा अस्ति, विद्वत्ता अस्ति, धनमपि अस्ति, धनं नास्ति इति नास्ति, यतः ते तथा तपः कृतवन्तः सन्ति, धनमपि अस्ति, परन्तु धनविषये चर्चा नास्ति, ज्ञानविषये चर्चा अस्ति। धनं स्वाभाविकमस्ति, आगच्छति, अतः तेषां जन्म सफलं भवति। बाल्यकालतः एव सर्वं शृणोति। बहु सामान्यम् उदाहरणं वदामि। एकं मित्रमस्ति, सः एकवारं यात्रायाम् आसीत्, अनन्तरं वयं कानिचन स्तोत्राणि आरब्धवन्तः पाठं कर्तुं, तथा विष्णुसहस्रनाम स्तोत्रम् आरब्धं। सः अदृष्ट्वा विष्णुसहस्रनाम स्तोत्रम् उक्तवान् अस्माभिः सह। अनन्तरं शिवमहिम्न स्तोत्रम् आरब्धं, तदपि उक्तवान्। एवं कानिचन स्तोत्राणि यदा पठितानि, अनन्तरं सः उक्तवान्, अहं पृष्टवान्, भवान् एतत् सर्वं भवान् तु चार्टर्ड् अकौण्टेण्ट् अस्ति, भवतः तु व्यवसायः अपि भिन्नः, भवान् कथम् सः उक्तवान्, न तथा न, अहं बाल्यकालतः एव एतत् सर्वं स्मरामि। एकाकी वक्तुं कष्टं भवति, कदाचित् विस्मरणं भवति, परन्तु बाल्यकाले मम माता प्रातः यदा पूजां करोति स्म तदा मामपि समीपे उपवेशयति स्म। अहं समीपे उपविशामि, सा पाठं करोति स्म, अहं शृणोमि स्म। प्रातः बाल्यकाले तु विद्यालये गमनमपि नासीत्, अतः एतत् सर्वं श्रुत्वा श्रुत्वा सर्वमपि मम कण्ठस्थम् अस्ति। पश्यतु, तात्पर्यं किमस्ति, यस्मिन् गृहे प्रातः कालतः यादृशी चर्चा, यादृशः विचारः, यादृशकर्माणि सन्ति, तस्मिन् गृहे ते बालाः तथैव पोषणं प्राप्नुवन्ति। अतः अस्माभिः चिन्तनीयं भवति, दृढतरम् अस्तु, एतत्तु अन्येषां कृते अस्ति, इदानीं तु अस्माकं कृते, स्वस्य कृते मया किं करणीयमस्ति। इदानीं मम तादृशानि यानि कर्माणि सन्ति, तानि कर्माणि सर्वथा त्याज्यानि। अन्यूनम् आरम्भः दोषनिन्दा दोषदर्शनतः करणीयम्। कस्यापि कदापि निंदा न करणीया। न करणीया इति कदाचित् किंचित् सरलम् अस्ति, परन्तु न श्रोतव्या इति सरलं नास्ति। कारणम् अस्माकं श्रोत्रद्वयं तथा अस्ति। कस्यचित् निंदा प्रशंसा अस्माकम् अस्ति चेत् श्रोत्रद्वयं बहु उत्साहं दर्शयति।
यदि अस्माकं प्रशंसा नास्ति उत्साहं न दर्शयति परन्तु कस्यचित् निन्दा अस्ति तर्हि बहु उत्साहं दर्शयति निन्दां श्रोतुम्। अतः निन्दां न कुर्मः इति प्रतिज्ञा सरला अस्ति प्रतिज्ञायाः पालनं, परन्तु निन्दां न शृणुमः तादृश प्रतिज्ञायाः पालनं कष्टकरं भवति। तादृश प्रतिज्ञाः इदानीं भवन्तु आरम्भः भवतु जीवने। यदि आरम्भः भवति एतादृशं चिन्तनं न कुर्मः, तृतीयं स्टेज् आगच्छति, तादृश विचारः अपि निन्दायाः मनसि अपि कस्यचित् विषये किञ्चित् आगच्छति, सः एवमस्ति त्यजतु, अनुक्षणं मास्तु भवतु, जगति सर्वेषां व्यवहारः तेषां तथा अस्ति, किमर्थं तस्मिन् विषये चिन्तनीयम्। अतः एवम् आरम्भं कुर्मः चेत् शनैः शनैः एवम् अस्माकं त्यागस्य प्रवृत्तिः यदा भवति, यत् त्यक्तुं न शक्नुमः तद् यदा त्यक्तानि भवन्ति तदा तादृशकर्माणि अपि त्यक्तानि भवन्ति अपि। अर्थात् अत्र तु किमस्ति, एतत् सोपानं पश्यतु, आरम्भतः उपदेशः, वेदाध्ययनं, तदनुसारं कर्माणि, कर्मयोगद्वारा आत्मनः शुद्धिः, अंतःकरणस्य शुद्धिः, अंतःकरण शुद्धिद्वारा इदानीं अस्माकं समाधि षट्क संपत्तीनां प्राप्तिः, विवेकः, वैराग्यः इत्यादीनां तत्र अधिकारः अभवत्। तद् विषये अस्माकम् इदानीं किं वदामः, एकं स्वरूपम् आगतमस्ति। ततः पुनः अग्रे इतोपि अन्यानि यानि कर्माणि त्यक्तानि, अतः आशु गृहं त्यजतु इति यदुक्तम्, इत्युक्ते एकान्तसेवनं चिन्तनं। यदा एवं स्थितिः अभवत् अनन्तरम् अनुक्षणं किञ्चित् सत्सङ्गः, सत्सङ्गस्य प्राप्तिः, आचार्यदर्शनं, तस्य सम्मुखम् उपविश्य संशयानां निराकरणं, किञ्चित् श्रवणं तद्विषये अभवत्। ततः इदानीं दृढतरकर्माणि अपि, यतः एतावता किमस्ति, कानिचन तादृश अपि कर्माणि सन्ति यथा सन्ध्यावन्दनम् इत्यादिकं, तद् नियमितमस्ति, दृढमितमस्ति, दृढमस्ति, दृढतरमस्ति। अतः तानि कर्माणि, तादृशकर्माणि अपि त्यक्त्वा सः सर्वव्यवहारं त्यक्त्वा चतुर्थम् आश्रमं प्रवेष्टुं तस्य निर्देशः भवति, सन्न्यस्त आश्रमः इति। अतः चतुर्थ आश्रमस्य कृते एषा साधना अस्ति अस्माकं दृढतरं कर्म आशु संत्यज्यताम् इति। स्क्रीन पश्यामि स्म, आम् प्राप्तं, दर्शयामि भवतां कृते, न चेत् अहं तु वदन् भवामि। शमादमादिद्वारा किं प्राप्यते, अंतर्मुखता प्राप्यते। अस्माभिः पूर्वमेव उक्तं, वयम् आत्मचिन्तनं कुर्मः, आत्मनिरीक्षणं कुर्मः, ततः एव के व्यवहाराः भवन्ति, के व्यवहाराः त्यक्तव्याः, के व्यवहाराः अनावश्यकाः, चिन्तनमेव न करणीयम् इत्यादि निर्णयाः अन्तः एव भवन्ति स्वयमेव। अतः एवं दिने एकवारम् अन्तर्निरीक्षणं करोति चेत् समयं प्राप्य कालान्तरेण यदा कदापि यत्किमपि कर्म भवति तत्र अस्माकम् आत्मनिरीक्षणं भविष्यति। ओ एतद् न आवश्यकम्, एतद् आवश्यकं न आसीत् इत्यादि। अतः एवं कृत्वा अंतर्मुखता प्राप्यते। अर्थात यानि इंद्रियाणि यत् मनः पूर्वं विषयान् प्रतिधावनं करोति स्म, तानि एव इंद्रियाणि इदानीं शान्ततया तिष्ठन्ति। मनः अन्तः अंतर्मुखतां प्राप्नोति, अन्तः स्थित्वा विचारं करोति। अर्थात मनसः प्रवृत्तिद्वयमस्ति, एकं तु अन्तः, एकं बहिर्। विषयानां कृते धावनं करोति, बहिर्गच्छति, धावनं न करोति, स्वात्मनि तिष्ठति,
स्वात्मनि तिष्ठति तदेव अस्ति अंतर्मुखता। मनः तु संकल्पं विकल्पं सदा करोति, परंतु विषयान् त्यक्त्वा इदानीम् आत्मनि संकल्प विकल्पं करोति इत्युक्ते स्वस्य विषये विचारं करोति, स्वस्वरूप विषये विचारं करोति। एवं कृत्वा के गुणाः सन्ति, के दुर्गुणाः सन्ति, के गुणाः अस्मासु न सन्ति, ते गुणाः प्राप्तव्याः, ये दुर्गुणाः सन्ति ते त्यक्तव्याः। अतः एवं दुर्गुणानां त्यागद्वारा सद्गुण विकासद्वारा व्यक्तित्वं विकस्यते, उत्तम व्यक्तित्वं भवति। सर्वदा चञ्चलः शान्ततया तिष्ठति, जनानामपि आश्चर्यं भवति, ओहो कथम् एतस्य मनसि कियती शान्तिः दृश्यते, पश्यतु। एवं सः शान्तचित्तेन भूयते, तस्य चित्तं शान्तं। पूर्वं संकल्प विकल्पः शान्तः भवति, संकल्प विकल्पः नास्ति चेत् बुद्धेः कार्यं नास्ति, निर्णयं कर्तुं बुद्धिः शान्ता अस्ति। बुद्धिः शान्ता अस्ति, अनन्तरम् अन्ये केचन विषयाः न प्राप्यन्ते, अतः चित्तमपि शान्तम् अस्ति। चित्ते अपि नूतनं किमपि न आगच्छति, पुरातनं यदस्ति नावश्यकं न चिन्तयति, अतः शान्तचित्तेन भूयते, आत्मनिर्भरेण भूयते। एवं तस्य जीवनम् आत्मनिर्भरं जीवनं भवति, अर्थात् स्वस्य आधारितं भवति। दृढ़तरं कर्माणि त्यक्तुं सः धैर्यं प्राप्नोति। एवं आध्यात्मिक यात्रायै पाथेयं स्वीकृतम्। एतावता अस्माभिः अस्माकम् आध्यात्मिक यात्रा कथं करणीया तदर्थं पाथेयं। पाथेयम् इत्युक्ते टिफिन्, पथि भोक्तुं योग्य पदार्थः एव पाथेयम् इति उच्यते। अर्थात् यदा वयं कुत्रचित् गच्छामः तदा किमपि टिफिन् स्वीकुर्मः। टिफिन् न चेत् इदानीं जनाः किमपि खादितुं स्वीकुर्वन्ति, पैकेट् किमपि स्थापयन्ति, खादन्ति, तत्सर्वं पाथेयमेव मार्गे खादितुं भवति। अतः आध्यात्मिक यात्रा निमित्तम् अस्माकं पाथेयं किमस्ति? अस्माकं पाथेयम् अस्ति वैदिक ज्ञानं। वैदिक ज्ञानं प्राप्य किं कर्तव्यं किं न कर्तव्यं तस्य विचारः, तद वैदिक ज्ञानान्तर्गतम्। अनन्तरं कर्मयोग दृष्ट्या कर्म, अंतः शुद्धिः, अंतः शुद्धि द्वारा एव विवेक वैराग्यादीनां पालनं संवर्धनं, तद्वारा इदानीम् अनावश्यक सर्वेषामपि कर्मणां त्यागः। इदानीम् एतदेव विवेकः, वैराग्यं, समाधि षट्क संपत्तिः इत्येव अस्ति अस्माकं पाथेयम्। एतावता अस्माभिः विवेकः प्राप्तः, वैराग्यमपि प्राप्तम्, अनन्तरं समाधि षट्क संपत्तयः अपि अस्माकं समीपे सन्ति। एतत् सर्वं स्वीकृत्य इदानीम् अस्माकम् आध्यात्मिक यात्रा सुखेन सम्पत्स्यते। अस्तु, तस्य अर्थः कः? धर्मार्थ काम रूप नौकया यात्रा संपन्ना। अर्थात सा या नौका, अर्थात का नौका? धर्म रूप नौका। नौका नाम बोट, अर्थ रूप नौका, काम रूप नौका। धर्म अर्थ काम, कामिति इच्छा रूप नौका, धन रूप नौका, विषयादि रूप धर्म रूप नौका। एवं धर्मार्थ काम रूप या नौका आसीत्, तया द्वारा सांसारिक जगतः यात्रा इत्युक्ते ब्रह्मचर्यावस्था, गृहस्थावस्था, पुनश्च वानप्रस्थावस्था। ब्रह्मचर्यं, गार्हस्थ्यं, वानप्रस्थम्, एतत्त्रयमस्ति धर्मार्थ काम रूप नौका। धर्मार्थ काम रूप नौकया एषा यात्रा अस्माकं संपन्ना। इतः परं चतुर्थाश्रमस्य नौका अन्या स्वीकरणीया अस्ति। व्हीकल चेंज करणीयमस्ति। तत् किमस्ति? तदर्थं
किंचित भिन्न रूपेण यात्रा करणीया भवति। अतः सा भिन्न रूपेण यात्रा अस्ति, तस्यां यात्रायां पूर्वतन सर्वाणि कर्माणि त्यक्त्वा इदानीं किंचित पृथक् कर्माणि आगच्छन्ति। तानि सन्ति श्रवणं, मननं, निदिध्यासनं, ध्यानम् इति कर्माणि भवन्ति। तद्विषये अग्रे उपदेशाः भवन्ति। अर्थात् पुनरेकवारं वदामि, आरम्भे किमुक्तं, काम्ये मतिस्त्यज्यताम् इति उक्तं। तदनन्तरं किमुक्तं, निजगृहात् तूर्णं विनिर्गम्यताम् इति उक्तम्। इदानीं किमुक्तं, सद्यः एव शिष्टानि दृढकर्माणि नित्यादीनि अपि त्यक्तुं सूच्यते। तानि अपि त्यक्तव्यानि। दृढकर्म, दृढतरं कर्म आशु संत्यज्यताम्। ततः पुनः किमुच्यते, चतुर्थ सोपान निमित्तं प्रवेशः अस्ति। अतः एकवारं श्लोकं पश्यामः। संगः सत्सु विधीयतां भगवतो भक्तिर्दृढाधीयतां शान्त्यादिः परिचीयतां दृढतरं कर्माशु संत्यज्यताम्। अर्थः सत्सु संगः अस्माभिः विहितः, भगवती अस्माकं भक्तिः अपि दृढ़ा कृता। शमदमादि रूप ये गुणाः सन्ति तेषामपि आधानं कृतम्। इदानीं मम मनः मां न नर्तयति, मम मनः यथा वदति तथा अहं करोमि इति नास्ति। इदानीम् अहं यत् योग्यमस्ति तदनुसारमेव कर्तुं मनसः कृते अपि आदेशं कर्तुं शक्नोमि, ऑर्डर कर्तुं शक्नोमि, तत्सामर्थ्यम् अस्ति। एवं एषा स्थितिः अस्ति। एषा स्थितिः यदा आगता अस्ति तदा इदानीम् एकं किमपि कर्तुं पूर्वतनं प्राचीनं किमपि त्यक्तव्यं भवति। उदाहरणं यथा यदि ट्रेन प्राप्तव्यम् अस्ति तर्हि अस्माकं स्कूटर बाइसिकल वा त्यक्तव्यं भवति, तदा ट्रेन गृहीतव्यं भवति। फ्लाइट स्वीकरणीयम् अस्ति चेत् एयरपोर्ट पर्यन्तमेव अन्यानि व्हीकल्स् भवन्ति, ततः तानि व्हीकल्स् तत्र अग्रे कार्याय न भवन्ति। एवमेव एकं व्हीकल त्यक्त्वा इदानीम् अपरं व्हीकल स्वीकरणीयम् अस्ति। अतः आश्रमत्रयस्य इदानीं या कापि सुविधाः, यानि कर्माणि सर्वाणि त्यक्त्वा इदानीं चतुर्थस्य आश्रमस्य कृते अर्थात् पूर्णतः आत्मचिन्तनस्य कृते उपायाः ये सन्ति ते प्राप्तव्याः सन्ति। तदर्थम् एतत् सोपानमस्ति। अस्तु, एतद् यत् सोपानमस्ति, एतत् सोपानं किंचित विशेषं समयं याचते। अत्र केवलं भूमिकां स्थापयित्वा अनन्तरम् अग्रिमसत्रे वयं चिन्तयिष्यामः। सन्यासः अपि द्विधा भवति। एकं विविदिशा सन्यासः भवति, द्वितीयः अस्ति विद्वत् सन्यासः भवति। गत सप्ताहे एका बालिका माम् एकं प्रश्नं कृतवती, वाट्सएप द्वारा पृष्टवती। मम काश्चन सख्यः सन्ति, बाल्यकालतः एव जैनसख्यः सन्ति, बाल्यकालतः एव दीक्षां स्वीकृतवत्यः। इदानीं जगत् किमस्ति, संसारः कः अस्ति, किमपि न जानन्ति, कोऽपि अनुभवः नास्ति। अनुभवं विना त्यागः योग्यः वा? तस्य त्यागस्य कः अर्थः यस्मिन् विषये ज्ञानमेव नास्ति? तादृशप्रश्नाः आसन्। तदानीं तस्य कानिचन उत्तराणि मया दत्तानि अपि आसन्, सन्तोषः अपि आसीत्। आहत्य
तादृशी एका यात्रा अस्ति यत्र विषयानां ज्ञानं नास्ति, परन्तु कस्यचित् ज्ञानम् अस्ति, अन्यस्य ज्ञानम् अस्ति। अतः अन्यस्य ज्ञानमपि अस्माकं कृते सहायकं भवति। उदाहरणं यथा विषं पॉइजन अस्ति, पॉइजन अनुभवं कर्तुं तत् सेवनीयम् इति आवश्यकता नास्ति, अन्यः कोऽपि वदति चेत् पर्याप्तम्। एवं संसारः यदि पॉइजन रूपम् अस्ति, विषरूपम् अस्ति, तर्हि संसारस्य अनुभवः करणीयः एव इति आवश्यकः नास्ति। एवं चिन्तनं कस्यचित् अनुभवस्य आधारेण अपि कर्तुं शक्यते, स्वस्य अनुभवस्य आधारेण अपि कर्तुं शक्यते। आहत्य यदा ज्ञानम् उत्पन्नं तदानीं त्यागः कृतः, यदा ज्ञानम् उत्पन्नं नास्ति तदा ज्ञानोत्पन्नतायाः पूर्वम् अपि तदर्थं प्रयासः इति द्विधा प्रयासः भवति। अतः तद्विषये अस्माकं सन्न्यासविषये अग्रिमसत्रे अहं पुनः वर्णनं करिष्यामि। समयः अधिकः अभवत्। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम शांति शांति शांति। ओम धन्यवादः, प्रणामः। ओम ओम। धन्यवादः महोदय। समयस्य ज्ञानं नासीत् अद्य। घटी किञ्चित् उष्णता अस्ति पार्श्वे, न दृष्टमेव। माताजी नमस्ते। नमस्ते। नमस्काराः, धन्यवादः। धन्यवादः स्वामीजी रेकॉर्ड स्थगयतु। स्थगयतु। धन्यवादः। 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 ओम ओम।